ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम्। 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 ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम्।
ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् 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 ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम्
ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम्
ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम् ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धानम् उर्वरुकामिव बन्धनं मृत्योर्मुक्षीयमामृतार्थम्